श्रीशुक उवाच दुर्योधनसुतां राजन्लक्षणां समितिञ्जयः स्वयंवरस्थामहरत्साम्बो जाम्बवती सुतः कुरवः कुपिता ऊचुर्दुर्विनीतोऽयमर्भकः कदर्थीकृत्य नः कन्यामकामामहरद्बलात् बध्नीतैनं दुर्विनीतं किं करिष्यन्ति वृष्णयः येऽस्मत्प्रसादोपचितान् दत्तान्नो भुञ्जते महीम् निगृहीतं सुतं श्रुत्वा यद्येष्यन्तीह वृष्णयः भग्नदर्पाशमं यान्ति शीर्णदन्ता इवाहयः इति कर्णं समालोक्य भूरिश्रवसुयोधनौ सदुःशासनगान्धारौ दुर्मन्त्रैकान्तशीलिनौ एतेऽतिक्रम्य विदुरङ्गान्धारीं च यशस्विनीम् साम्बमारेभिरे बद्धुं कुरु वृद्धैरसङ्गताः दृष्ट्वानुधावतः साम्बो धार्तराष्ट्रान् महारथः प्रगृह्य रुचिरं चापन्तस्थौ सिंह इवैकलः ते तञ्जिघृक्षवः क्रुद्धं तिष्ठ तिष्ठेति वादिनः आसाद्य धन्विनो बाणैः कर्णमुख्याः समाकिरन् सोऽतिबद्धः कुरुश्रेष्ठ कुरुभिर्यदुनन्दनः नामृष्यत्तत्परिभवन् दण्डाहत इवोरगः विस्फार्य सुमहच्चापं सर्वान् विव्याधसायकैः कर्णादीन् सहयाग्रण्यांस्तावद्भिर्युगपत्पृथक् चतुर्भिश्चतुरो वाहानेकैकेन च सारथीन् रथिनश्च महेश्वासास्तस्य तत्तेभ्य पूजयन् तन्तु ते विरथं चक्रुश्चत्वारश्चतुरो हयान् एकस्तु सारथिं जघ्ने चिच्छेदान्यः शरासनम् ते तथा विरथं कृत्वा कृच्छ्रेण कुरवो युधि कुमारं गृह्य कन्यां च स्वपुरं जयिनो विशन् तच्छ्रुत्वा नारदोक्तेन राजन् सञ्जातमन्यवः कुरून् प्रत्युद्यमं चक्रुरुग्रसेन प्रचोदिताः सान्त्वयित्वा तु तान् रामः संक्रुद्धान् वृष्णिपुङ्गवान् नैच्छत्कुरूणां वृष्णीनां कलिङ्कलहशङ्कितः जगामहास्तिनपुरं रथेनादित्यवर्चसा ब्राह्मणैः कुलवृद्धैश्च वृतश्चन्द्र इव ग्रहैः गत्वा गजाह्वयं रामो बाह्योपवनमाश्रितः उद्धवं प्रेषयामास धृतराष्ट्राय शान्तये सोऽभिवन्द्याम्बिकापुत्रं भीष्मं द्रोणं च बाह्लिकम् दुर्योधनं च विधिवदब्रवीद्राममागतम् तेति प्रीताः समाकर्ण्य प्राप्तं रामं सुहृत्तमम् तमर्चयित्वाभिययुः सर्वे मङ्गलपाणयः तं संगम्य यथा न्यायं गामर्घ्यं च न्यवेदयन् तेषां ये तत्प्रभावज्ञाः प्रणेमुः शिरसा बलम् बन्धून् कुशलिनः श्रुत्वा पृष्ट्वा शिवमनामयम् परस्परमथो रामो बभाषे विक्लवं वचः उग्रसेनः क्षितीशेषो यद्व आज्ञापयत् प्रभुः तदव्यग्रधियः श्रुत्वा कुरुध्वं मा विलम्बितम् यद्यूयं बहवस्त्वेकं जित्वा धर्मेण धार्मिकम् अबध्नीताथ तन्मृष्ये बन्धूनामिष्टकाम्यया वीर्यशौर्यबलोन्नद्धमात्मशक्तिसमं वचः कुरवो बलदेवस्य निशम्योचुः प्रकोपिताः अहो महच्चित्रमिदं कालगत्या दुरत्ययम् आरुरुक्षत्युपानद्वैशिरो मुकुटसेवितम् एते यौनेयसम्बन्धाः सहशय्यासनाशनाः वृष्णयस्तुल्यतान्नीता अस्मद्दत्तनृपासनाः चामरव्यजने शङ्खमातपत्रं च पाण्डुरम् किरीटमासनं मह्यं भुञ्जन्त्यस्मदुपेक्षया अलं यदूनान्नरदेवलाञ्छनैर्दात्रप्रतीपैः फणिनामिवामृतैः येऽस्मत्प्रसादोपचिता हि यादवा आज्ञापयन्त्यद्य गतत्र पावत
कथमिन्द्रोऽपि कुरुभिर्भीष्मद्रोणार्जुनादिभिः अदत्तमवरुन्धीतसिंहग्रस्त इवोरणः। श्रीशुक उवाच जन्मबन्धुश्रियोन्नद्धमदास्ते भरतर्षभ आश्राव्य रामन् दुर्वाक्यैरटव्यां पुरमाविशन् दृष्ट्वा कुरूणान् दौशील्यं श्रुत्वा वाच्यातिवाच्यताम् अवोचत्कोपसंरब्धो दुष्प्रेक्ष्यः प्रहसन्मुहुः नूनन्नाम मदोन्नद्धाः शान्तिन्नेच्छन्त्यसाधवः तेषां हि प्रशमो दण्डः पशूनां लघुटो यथा अहो यदूंसु संरब्धान् कृष्णं च कुपितं शनैः सान्त्वयित्वाहमेतेषां शममिच्छन्निहागतः त इमे मन्दमतयः कलहातिरताः खलाः तस्मात्तं मामवज्ञाय दुर्भाषां मानिनो ब्रुवन् नोग्रसेनः किल विभुर्भोजवृष्ण्यन्धकेश्वरः शक्रादयो लोकपाला यस्यादेशानुवर्तिनः सुधर्माक्रम्यते येन पारिजातो मराङ्घ्रिपः आनीय भुज्यते सोऽसौ न किलाध्यासनार्हकः यस्य पादयुगं साक्षाच्छ्रीरूपास्तेऽखिलेश्वरी स नार्हति किल श्रीशो नरदेवपरिच्छदान् यस्याङ्घ्रिपङ्कजरजोऽखिललोकपालमौल्युत्तमैर्धृतमुपासिततीर्थतीर्थम् ब्रह्मा भवोऽहमपि यस्य कलाकलांशाः श्रद्धामहे सुचिरमस्य नृपासनं क्व भुज्यते कुरुभिर्दत्तं भूखण्डं वृष्णिभिः किल उपानहः किल वयं स्वयं तु कुरवः शिरः अहो ऐश्वर्यमत्तानां मत्तानामिव मानिनाम् असम्बद्धा गिरो रूक्षाः कः सहेतानुशासिता अद्य निष्कौरवां पृथ्वीं करिष्यामीत्यमर्षितः गृहीत्वा हलमुत्तस्थौ दहन्निव जगत्त्रयम् लाङ्गलाग्रेण नगरमुद्विदार्य गजाह्वयम् विचकर्षसगङ्गायां प्रहरिष्यन्नमर्षितः जलयानमिवाघूर्णं गङ्गायान्नगरं पतत् आकृष्यमाणमालोक्य कौरवा जातसम्भ्रमाः तमेव शरणं जग्मुः सकुटुम्बाजिजीषवः सलक्षणं पुरस्कृत्य साम्बं प्राञ्जलयो ब्रुवन् राम रामाखिलाधारप्रभावन्न विदामते मूढानान्नः कुटुम्बीनां क्षन्तुमर्हस्य धीश्वर स्थित्युत्पत्तिलयानां त्वमेको हेतुर्निराश्रयः लोकान् क्रीडनकानीश बहवस्ते वदन्ति हि त्वमेव मूर्ध्नीदमनन्तलीलया भूमण्डलं बिभर्षि सहस्रमूर्धन् अन्ते च यस्वात्मनिरुद्धविश्वस्येषे द्वितीयः परिशिष्यमाणः कोपस्तेऽखिलशिक्षार्थन्न द्वेषान्न च मत्सरात् बिभ्रतो भगवान् सत्वं स्थितिपालनतत्परः नमस्ते सर्वभूतात्मन् सर्वशक्तिधराव्यय विश्वकर्मन्नमस्तेऽस्तु त्वां वयं शरणं गताः एवं प्रपन्नैः संविघ्नैर्वेपमानाय नैर्बलः प्रसादितः सम्प्रसन्नो मा भैष्टेत्यभयं ददौ प्रतिगृह्यतु तत्सर्वं भगवान् सात्वतर्षभः ससुतः सस्नुषः प्रायात् सुहृद्भिरभिवन्दितः ततः प्रविष्टः स्वपुरीं हलायुधः समेत्य बन्धूननुरक्तचेतसः शशंस सर्वं यदुपुङ्गवानां मध्ये सभायां कुरुषु स्वचेष्टितम् अद्यापि वः पुरं ह्येतत् सूचयद्रामविक्रमम् समुन्नतं दक्षिणतो गङ्गायान्ननुदृश्यते। श्रीशुक उवाच वृष्णिष्वासीद्यदुश्रेष्ठः श्रुतदेव इति श्रुतः कृष्णैकभक्त्या पूर्णार्थः शान्तः कविरलं पटः स उवास विदेहेषु मिथिलायां गृहाश्रमे अनीहया गताहार्यो निवर्तितजपक्रियः
यावन्मात्रं त्वहरहर्दैवादुपनमत्ययम् नाधिकं तपसा तुष्टः क्रियाश्चक्रे यथोचिताः तथा तद्राष्ट्रपालो भूद्बहुलाश्व इति श्रुतः मैथिलो निरहं मान उभावप्यच्युतप्रियौ तयोः प्रसन्नो भगवान् दारुकेणाहृतं रथम् आरुह्य सहितो विप्रैर्नियतैर्ब्रह्मवादिभिः सहितः सात्वतः श्रेष्ठो मुनिभिस्तत्त्वदर्शिभिः कदाचित् कौरवश्रेष्ठविदेहाय ययौ प्रभुः नारदो वामदेवोत्रिः कृष्णो रामोऽसितोरुणिः अहं बृहस्पतिः कण्वो मैत्रेयश्च पराशरः वसिष्ठः काश्यपश्चैव भरद्वाजोऽथ गौतमः तत्र तत्र समायान्तं पौराजानपदान्विताः उपतस्थुः सार्घ्यहस्तालोकाः सूर्यमिवोदितम् आनर्तधन्वकुरुजाङ्गलटङ्कमत्स्यपाञ्चालकुन्तिमधुकैकयकोसलार्णाः अन्ये च तन्मुखसरोजमुदारहासस्निग्धे क्षणं नृपपपुर्दृशिभिर्नृनार्यः तेभ्यः स्ववीक्षणविनष्टतमिस्रदृग्भ्यः क्षेमं त्रिलोकगुरुरर्थदृशं च यच्छन् शृण्वन् दिगन्तधवलं स्वयशोऽशुभघ्नं गीतं सुरैर्नृभिरयाच्छनकैर्विदेहान् तेच्युतं प्राप्तमाकर्ण्यपौराजानपदा नृप अभ्ययुर्मुदितास्तस्मै गृहीतारहणपाणयः दृष्ट्वा तमुत्तमश्लोकं प्रीत्युत्फुल्लामलाशयाः उद्धृताञ्जलिभिर्नेमुः श्रुतपूर्वं तथा मुनीन् स्वानुग्रहाय सम्प्राप्तं सत्यभूतं जगद्गुरुम् मैथिलः श्रुतदेवश्च पादयोः पेततुः प्रभोः निमन्त्रयेतान् दाशार्हमातिथ्येन सह द्विजैः मैथिलः श्रुतदेवश्च युगपत्सन्नताञ्जली भगवांस्तदभिप्रेत्य तयोः प्रियचिकीर्षया उभयोरविशद्गेहं रूपाभ्यां तदलक्षितः श्रोतुमप्यसतान् दूरान् जनकः स्वगृहागतान् आनीतेष्वासनाग्र्येषु सुखासीनान् महामनाः प्रवृद्धभक्त्युरोत्कर्षहृदयास्राविलेक्षणः नत्वा तदङ्घ्रीन् प्रक्षाल्य तदपो लोकपावनीः सकुटुम्बो वहन्मूर्ध्नि पूजयाञ्चक्र ईश्वरम् गन्धमाल्याम्बराकल्पधूपदीपार्घ्यगोवृषैः वाचा मधुरया प्रीणन्निदमाहान्नतर्पितान् पादावङ्कगतौ विष्णोरामृजञ्छनकैर्मुदा राजोवाच भवान् वै सर्वजीवानामात्मा साक्षी सुहृद्विभुः अथ नस्त्वत्पदाम्भोजं स्मरतान् दर्शनं गतः स्ववचस्तदृतं कर्तुमस्मदृग्गोचरो भवान् यदा त्वेकान्तभक्तानामात्मानन्तो रजाः प्रियः को नु त्वच्चरणाम्भोजमेवं विद्विसृजेत् प्रभो निष्किञ्चनानां शान्तानां मुनीनां यस्त्वमात्मदः योऽवतीर्य यदोर्वंशे नृणां संसरतामिह यशोवितेनेतच्छान्त्यै त्रैलोक्यविकृतापहः नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नारायणाय ऋषये स्वशान्ततपईयुषे दिनानि कतिचिद्भूमन् गृहेनो निवसन्निजैः समेतः पादरजसा पुनीहीदन्निमेः कुलम् इत्युपामन्त्रितो राज्ञा भगवान् लोकभावनः उवास कुर्वन् कल्याणं मिथिलानरयोषिताम् श्रुतदेवोच्युतं प्राप्तं स्वगृहाञ्जनको यथा मत्वा मुनींश्च सन्तुष्टो धुन्वन् वासो ननर्तः तृणपीठे सशिष्यां स्थानास्त्रितेषूपवेश्य सः स्वागतेनाभिवन्द्याङ्घ्रिं सभार्यो वनिजे मुदा तदम्भसा महाभाग आत्मानं स्वगृहान्वयम्
स्नापयाञ्चक्र उद्धर्षो लब्ध सर्वमनोरथः सिद्धार्हणो क्षीरशिवामृताम्भसामृतासुरभ्या तुलसीकुशाम्बुजैः आराधयामास यथोपपन्नया सपर्यया सत्त्वविवर्धमानया सतर्कयामास कुतो ममापतद्गृहान्धकूपे पतितस्य सङ्गमः यः सर्वतीर्थास्पदपादरेणुभिः कृष्णेन चाध्यात्मनिकेतभूसुरैः सूपविष्टान् कृतातिथ्यान् श्रुतदेव उपस्थितः स भार्यस्वजनापत्य उवाचाङ्घ्र्यभिमर्शनम् श्रुतदेव उवाच अद्य नो दर्शनं प्राप्तः परः परमपूरुषः य इदं शक्तिभिः सृष्ट्वा विभजत्यात्मसत्तया यथाशया नः पुरुषो मनसा चात्ममायया सृष्ट्वा लोकं परं स्वाप्नमवरुध्यावभासते शृण्वताङ्गदतां शश्वद्दर्शिनामभिनन्दताम् नृणां संवसतान्नित्यं हृदि स्थो यो मलात्मनाम् हृदि स्थोऽप्यथ दूरस्थः कर्मविक्षिप्तचेतसाम् आत्मशक्तिभिरग्राह्यो ह्यर्थाकारो गुणात्मकः नमोऽस्तु तेऽध्यात्मविदां परात्मने सर्वात्मने स्वात्मविभक्तमूर्तये सकारणाकारणलिङ्गमीयुषे स्वमायया संवृतदृष्टये नमः सत्वं शाधिस्वभृत्यान्नः किञ्चेष करवामहे एतदन्तो नृणां क्लेशो यद्भवानक्षगोचरः श्रीशुक उवाच तदुक्तमित्युपाकर्ण्य भगवान् प्रणतार्तिः गृहीत्वा पाणिना पाणिं प्रहसन्तमुवाचः श्रीभगवानुवाच ब्रह्मंस्तेऽनुग्रहार्थाय सम्प्राप्तान् विद्यमून्मुनीन् सञ्चरन्ति मया लोकान् पुनन्तः पादरेणुभिः देवाः क्षेत्राणि तीर्थानि दर्शनस्पर्शनार्चनैः लोकान् पुनन्ति कालेन तदप्यर्हत्तमेक्षया ब्राह्मणा जन्मनः श्रेष्ठाः सर्वेषां प्राणिनामिव तपसा विद्यया तुष्ट्या किमु मत्कथया पुनः न ब्राह्मणान्मे दयितं रूपमेतच्चतुर्भुजम् सर्ववेदमयो विप्रः सर्वदेवमयो ह्यहम् दुष्प्रज्ञा अविदित्वैनमवजानन्त्यसूयवः गुरुं मां विप्रमात्मानमर्चादाविति दृष्टयः चराचरमिदं विश्वं भावये चास्य दैवतम् मद्रूपाण्येभिरेतस्यान् धत्ते विप्रो मदीक्षया तस्माद्ब्रह्मऋषीनेतान् ब्रह्मज्ञान् श्रद्धयार्चय एवं विदार्चितोऽस्म्यद्धा नान्यथा सुविभूतिभिः स इत्थं प्रभुणादिष्टः सह कृष्णान् द्विजोत्तमान् आराध्यैकान्तभावेन मैथिलश्चापतुर्गतिम् एवं स्वभक्तयो राजन् भगवान् भक्तभक्तिमान् उषित्वा दिश्य सन्मार्गं पुनर्द्वारावतीमगात् राजोवाच देवासुरमनुष्येषु ये भजन्त्यशिवं शिवम् प्रायस्ते धनिनो ब्रह्मन् न तु लक्ष्मीपतिं हरिम् एतद्वेदितुमिच्छामि सन्देहोऽत्र महान्हिनः विरुद्धशीलयोः प्रभ्वोर्विरुद्धां भजतोर्गतिम् श्रीशुक उवाच शिवः शक्तियुतः शश्वत्त्रिलिङ्गो गुणसंवृतः वैकारिकस्तैजसश्च तामसश्चेत्यहन्त्रिधा ततो विकारा अभवन् षोडशामीषु पञ्चसु उपाधावन् विभूतीनां सर्वासामश्नुते गतिम् हरिस्तु निर्गुणः साक्षात् पुरुषः प्रकृतेः परः स सर्वदृगुपद्रष्टा तं भजन् निर्गुणो भवेत् निवृत्तेष्वश्वमेधेषु राजायुष्मत्पितामहः शृण्वन् भगवतो धर्मान् पृच्छदिदमच्युतम् स चाह भगवांस्तस्मै प्रीतः शुश्रूषवे प्रभुः
नृणान्निःश्रेयसार्थाय योऽवतीर्णो यदोः कुले। श्रीभगवानुवाच यस्याहमनुगृह्णामि हरिष्ये तद्धनं शनैः ततो धनं त्यजन्त्यस्य स्वजना दुःखदुःखितम्। स यदा वितथोद्योगो निर्विण्णः स्याद्धने हया मत्परैः कृतमैत्रस्य करिष्ये तदनुग्रहम्। तद्ब्रह्म परमं सूक्ष्मं चिन्मात्रं सदनन्तकम्। अतो मां सुदुराराध्यं हित्वान्यान् भजते पुनः। ततस्त आशुतोषेभ्यो लब्धराज्यश्रियोद्धताः प्रमत्ता वरदान् देवान् विस्मरन्त्यवजानते। श्रीशुक उवाच शापप्रसादयोरीशा ब्रह्मविष्णुशिवादयः सद्यः शापप्रसादोऽङ्गशिवो ब्रह्मा च नाच्युतः। अत्रैवोदाहरन्तीममितिहासं पुरातनम् वृकासुराय गिरिशो वरं दत्त्वापसङ्कटम्। वृको नामासुरः पुत्रः शकुनेः पथि नारदम् दृष्ट्वा शुतोषं पप्रच्छ देवेषु त्रिषु दुर्मतिः। सादिदेशगिरिशमुपाधावस्वसिद्धये सोल्पाभ्यां गुणदोषाभ्यामाशु तुष्यति कुप्यति। दशास्य बाणयोस्तुष्टस्तुवतोर्बन्दिनोरिव ऐश्वर्यमतुलं दत्त्वा तत आपसु सङ्कटम्। इत्यादिष्टस्तमसुर उपाधावत्सुयन्त्रितः केदार आत्मक्रव्येण जुह्वन्नग्निमुखं हरम्। देवोपलब्धिमप्राप्य निर्वेदात् सप्तमे हनी शिरोजिहीर्षुरसिना सतीर्थक्लिन्नमूर्धजः। तदा महाकारुणिकः स धूर्जटिर्यथावयव्यग्निरिवोत्थितो नलात् निगृह्य दोर्भ्यां भुजयोर्न्यवारयत्तत्स्पर्शनात् भूय उपाकृताकृतिः। तमाह चाङ्गालमलं वृणेष्व मे यथा निकामं वितरामि ते वरम्। शिवेन जीवेन नृणां प्रपद्यतामहो त्वयात्मा भृशमर्द्यते वृथा। देवात् स वव्रे पापीयान् वरं भूतभयावहम् यस्य पुंसः करं शीर्ष्णिधास्ये संम्रियतामिति। तच्छ्रुत्वा भगवान् रुद्रो दुर्मना इव भारत ओमिति प्रहसंस्तस्मै ददौ वरमृतं तथा। स तद्वरपरीक्षार्थं शम्भोः शीर्ष्णिवृकासुरः स्वहस्तं दातुमारेभे सोऽबिभेत् स्वकृताच्छिवः। तेनोपसृष्टः सन्त्रस्तः पराधावत् स वेपथुः यावदन्तं दिवो भूमेः कोष्ठानामधरं भुवः। अजानन्तः प्रतिविधिं तूष्णीमासन् सुरेश्वराः ततो वैकुण्ठमगमद्भास्वरं तमसः परम्। यत्र नारायणः साक्षान्यासिनां परमा गतिः शान्तानान्यस्तदण्डानां यतो नावर्तते गतः। तन्तथा व्यसनं दृष्ट्वा भगवान् वृजिनार्दनः दूरात् प्रत्युदितो भूपदारको योगमायया। मेखलाजिनदण्डाद्यैस्तेजसाग्निरिवज्ज्वलन् अभिवादयामास च तं कुशपाणिर्विनीतवत्। श्रीभगवानुवाच शाकुनेय भवान् व्यक्तं श्रान्तः किन्दूरमागतः क्षणं विश्रम्यतां पुंस आत्मायं सर्वकामधुक्। यदि न श्रवणायालं युष्मद्व्यवसितं विभो भण्यतां पुरुषः साधो पुंभिः स्वार्थः समीहते। श्रीशुक उवाच एवं भगवता पृष्टो वचसामृतवर्षिणा गतक्लमोऽब्रवीत्तस्मै यथा पूर्वमनुष्ठितम्। श्रीभगवानुवाच एवं चेत्तर्हि तद्वाक्यं वयं न श्रद्दधीमहि। यो दक्षशापात्पैशाच्यं प्राप्तः प्रेतपिशाचराट् रुषाक्रान्तशरीरोऽसौ न सत्यं वदते हरः। क्रोधयुक्ते कुतः सत्यं मूढोऽसि त्वं महासुर।
यदि वस्तत्र विश्रम्भो दानवेन्द्रजगद्गुरौ तर्ह्यङ्गापि स्वशिरसि हस्तन्यासः प्रदीयताम्। यद्यसत्यं वचः शम्भोः कथञ्चिद्दानवर्षभ तदय्यनञ्जह्य सद्वाचन्न च वक्ता नृतं पुनः। इत्थं भगवतश्चित्रैर्वचोभिश्च सुपेशलैः भिन्नधीर्विस्मृतः शीर्षे स्वहस्तं कुमतिर्व्यधात्। अथापतद्भिन्नशिरा वज्राहत इव क्षणात्। जयशब्दो नमः शब्दः साधुशब्दो भवद्भुवि। मुमुचुः पुष्पवर्षाणि हते पापे वृकासुरे देवर्षिपितृगन्धर्वामोचितः सङ्कटाच्छिवः। मुक्तं गिरिशमप्याह भगवान् पुरुषोत्तमः। अहो देवमहादेव पापोऽयं स्वेन पाप्मना हतः को नु कुतश्चापि जन्तुर्वै कृतकिल्बिषः। क्षेमी स्यात् किमु विश्वेशे कृतपापो जगद्गुरौ। यरेवमव्याकृतशक्त्युदन्वतः परस्य साक्षात् परमात्मनो हरेः। गिरीशमोक्षं कथयेत् शृणोति वा विमुच्यते संसृतिभिस्तथारिभिः। श्रीशुक उवाच सरस्वत्यास्तटे राजन् ऋषयः सत्रमासत वितर्कः समभूत्तेषां त्रिष्वधीशेषु को महान्। तस्य जिज्ञासया ते वै भृगुं ब्रह्मसुतं नृप तज्ञप्त्यै प्रेषयामासुः सोऽभ्यगात् ब्रह्मणः सभाम्। न तस्मै ब्रह्मणे स्तोत्रं चक्रे सत्त्वपरीक्षया तस्मै चुक्रोध भगवान् प्रज्वलन् स्वेन तेजसा। सात्मन्युत्थितं मन्युमात्मजायात्मनः प्रभुः अशीशमद्यथा वह्निं शमयेद्वारिणा प्रभुः। ततः कैलासमगमत्सतं देवो महेश्वरः परिरब्धुं समारेभे उत्थाय भ्रातरं मुदा। नैच्छत्तमशुभाचार इति देवश्चुकोपः शूलमुद्यम्य तं हन्तुमारेभे तिग्मलोचनः। पतित्वा पादयोर्देवी शमयामास तं गिरा इति कृच्छ्रात्ततो मुक्तः कैलासाद्रजताचलात्। मुनिर्जगाम वैकुण्ठं यत्र देवो जनार्दनः शयानं श्रिय उत्सङ्गे पदावक्षस्य ताडयत्। तत उत्थाय भगवान् सह लक्ष्म्या सतां गतिः स्वतल्पादवरुह्याशु ननाम शिरसा मुनिम्। आहते स्वागतं ब्रह्मन्निषीदात्रासने क्षणम् अजानतामागसन्नः क्षन्तुमर्हसि मानद। पुनीहि सह लोकं मां लोकपालांश्च मद्गतान् पादोदकेन भवतस्तीर्थानां तीर्थकारिणा। अद्याहं भगवन् लक्ष्म्या आसमेकान्तभाजनम् वत्स्यत्युरसिनो भूतिर्भवत्पादहतां हसि। श्रीवत्समिति नामापि जायतां पादलक्षणम्। श्रीशुक उवाच एवं ब्रुवाणे वैकुण्ठे भृगुस्तत्सार्द्रया गिरा निर्वृतस्तर्पितस्तूष्णीं भक्त्युत्कण्ठोऽश्रुलोचनः। पुनः स्वसत्रमासाद्य मुनीनां ब्रह्मवादिनां स्वानुभूतमशेषेण राजन् भृगुरवर्णयत्। तन्निशम्याथ मुनयो विस्मिता मुक्तसंशयाः भूयांसं श्रद्दधुर्विष्णुं यतः शान्तिर्यतो भयम्। धर्मः साक्षाद्यतो ज्ञानं वैराग्यं च चतुर्विधम् ऐश्वर्यं चाष्टधा यस्माद्यशश्चात्ममलापहम्। मुनीनां न्यस्तदण्डानां शान्तानां समचेतसाम् अकिञ्चनानां साधूनां यमाहुः परमां गतिम्। सत्वं यस्य प्रिया मूर्तिर्ब्राह्मणास्त्विष्टदेवताः भजन्त्यनाशिषः शान्तायं वा निपुणबुद्धयः। त्रिविधा मूर्तयस्तस्य राक्षसा असुराः सुराः गुणास्तन्मायया सृष्टाः सत्वं तत्रार्यदर्शनम्। श्रीशुक उवाच
इत्थं सारस्वता विप्रा नृणां संशयनुत्तये पुरुषस्य पदाम्भोजसेवया तद्गतिं गताः इत्येतन्मुनितनयस्य पद्मगर्भपीयूषं भवभयभित्परस्य पुंसः सुश्लोकैः श्रवणपुटैः पिबन्नभीक्ष्णं पान्थोऽथ भ्रमणपरिश्रमं जहाति राजोवाच ब्रह्मन् ब्रह्मण्यनिर्देश्ये निर्गुणे गुणवृत्तयः कथञ्चरन्ति श्रुतयः साक्षात् सदसतः परे बुद्धीन्द्रियमनः प्राणान् जनानामसृजत् प्रभुः मात्रार्थं च भवार्थं च आत्मने कल्पनाय च सैषा ह्युपनिषद्ब्राह्मी पूर्वेषां पूर्वजैर्धृता श्रद्धया धारयेद्यस्तां क्षेमं गच्छेद किञ्चनः अत्र ते वर्णयिष्यामि गाथान्नारायणोदिताम् नारदस्य च संवादमृषेर्नारायणस्य च एकदा नारदो लोकान् पर्यटन् भगवत्प्रियः सनातनमृषिं द्रष्टुं ययौ नारायणाश्रमम् योऽसौ भारतवर्षेऽस्मिन् क्षेमाय स्वस्तये नृणाम् धर्मज्ञानशमोपेतः साकल्यादास्थितस्तपः तत्रोपविष्टं ऋषिभिः कलापग्रामवासिभिः परीतं प्रणतो पृच्छदिदमेव कुरुद्वः तस्मा अवोचद्भगवान् ऋषीणां शृण्वतामिमाम् यो ब्रह्मवादः पूर्वेषां जनलोकनिवासिनाम् श्रीभगवानुवाच स्वायम्भुवं ब्रह्मसत्रं जनलोके भवत्पुरा तत्रत्यानां मानसानां मुनीनामूर्ध्वरेतसाम् श्वेतद्वीपं गतवति त्वयि द्रष्टुं तमीश्वरम् ब्रह्मवादः सम्प्रवृत्तः श्रुतयो यत्र शेरते तत्राप्ययमभूत्प्रश्नस्त्वं मां यदनुपृच्छसि तुल्यश्रुतपश्शीलास्तुल्यस्वीयारिमध्यमाः अपि चक्रुः प्रवचनमेकं शुश्रूषवोपरे सनन्दन उवाच स्वसृष्टमिदमापीयशयानं सहशक्तिभिः तदन्ते बोधयाञ्चक्रुस्तल्लिङ्गैः श्रुतयः परम् यथाशयानं सम्राजं वन्दिनस्तत्पराक्रमैः प्रत्यूषेभ्येत्य सुश्लोकैर्बोधयन्त्यनुजीविनः श्रुतयवूचुः जय जय जह्यजामजितदोषगृहीतगुणान् त्वमसि यदात्मना समवरुद्धसमस्तभगः अजजगदोकसामखिलशक्त्यबोधकते क्वचिदजयात्मनानुचरतोऽनुचरेन्निगमः बृहदुपलब्धमेतदवशेषतया यत उदगास्तमस्य विकृते विकृतः अतरुषयो दधुस्त्वयि मनोवचनाचरितं कथमयथा भवन्ति भुवि दत्तपदानि नृणाम् इति सूरयस्त्र्यधिपतेऽखिललोकमलक्षपणं तव कथामृताब्धिमवगाह्यतपांसि जहुः किमुत पुनः स्वधामविधुताशयकालगुणाः परमभजन्ति ये पदमजस्रसुखानुभवम् धृतय इवोच्छ्वसन्त्यसुहृदो यदि ते महदहमादयोण्डमसृजन् यदनुग्रहतः पुरुषविधान्वयोऽत्र चरमोत्तममध्यमादिषु यस्तव सदसतः परं प्रथयेदविशेषमृतम् उदरमुपासते यर्हि वर्त्मनि सूक्ष्मदृशः परिसरपद्धतिम् हृदयमारुणयोदहरम् तत उदगाच्चनन्दनपथाथ शिरः परमं पुनरिह यत् समेत्य न पतन्ति कृतान्तमुखे स्वकृतविचित्रयोनिषु विषन्निवहेतुतया भरतमतश्चकास्य नलवत् स्वकृतानुकृतिः अपि वितथा स्वमूष्ववितथोरुविधं मनसि निकटधियो नयन्त्यभिविपत्य तव प्रक्रमवत्स्वसत्कृतं पुरुषेषु धीषु तु बहिरन्तरसच्चरणे तव पुरुषवदन्त्यखिलशक्तिधृतस्वकृतम् इति विमृशन्ति कवयो निगमावपनं भजन्त उपासते भमध्यनिश्वसिताः
दुरवगमात्मतत्त्वनिगमाय तवाङ्मनसश्चरितमहामृताब्धिपरिवर्तपरिश्रमणाः न परिलशन्ति केचिदपवर्गमपीश्वरते चरणसरोजहंसकुलसङ्गविसृष्टगृहाः त्वदनुपथङ्कुलायमिदमात्मसुहृत्प्रियवच्चरन्ति तथोन्मुखास्त्वयि हिते प्रिय आत्मनि च न च रमन्त्यहो असदुपासनयात्महनो यदनुषया भ्रमन्त्यभवाः कुशरीरभृतः निभृतमोक्षहृदयोगयुजो हृदयं मुनय उपासते तदरयोऽपि ययुः स्मरणात् स्वनुरागतद्भवान् उरगेन्द्रभोगदण्डविषक्तधियो वयमपि ते समासमदृशोऽङ्घ्रिसरोजसुधाम् क इह नु वेद वक्तुमपेतजन्मलयो यत उदगादृशिरनुदेवगणा उभये तर्हि न सन्न चासदुभयन्न च कालजवः किमपि तत्र शास्त्रमपकृष्य शयीत यदा जनिमसतः सतो मृतिमजात्मनि ये च भिदां विपणमृते स्मरन्त्युपविशध्वनिमारुवतः त्रिगुणमयः पुमानिति यदबोधकृता त्वयि न भवेत्तदवबोधरसे सदिव मनस्त्रिवृत्त्वयि भवत्यसतां मनुजादयो विमृशन्त्यशेषमिदमार्ततयात्मविदः न हि विकृतं त्यजन्ति कनकस्य तदात्मतया स्वकृतमनुप्रविष्ट इदमात्मतया रसितम् तव ये परिचरन्त्यखिलतत्त्वनिकेततया ननु ते पदाक्रमन्त्यविगणय्य शिरोनिरतेः परिवयसे पशूनिव गिरा विबुधानपि तांस्त्वयि दृढसौहृदानुपुनन्ति न ते विमुखाः त्वमेकस्वराडखिलकारकशक्तिधरस्तव बलिमुद्वहन्ति ति च ये निमिषाः वर्षभुजोऽखिलक्षितिपतेरिव विश्वसृजो विदधति यत्र ये त्वधिकृता भवतश्चकिताः स्थिरचरजातयस्युरजये त्वनिमित्तयुजो विरह उदीक्षयेत्यदि परस्य विमुक्तसतः न हि परमस्य कश्चिदपरो न परस्य भवेत् व्ययत इवात्र यस्य च शून्यतुलसन्दधतः अपरिमिताध्रुवास्तनुभृतो यदि सर्वततो न हि न शास्यतेति नियमो ब्रुवते च तथा अजनपरिमुच्यतेऽत्र भवात् सततात् सममनुजानता ततमनन्तमदुष्टतया न घटत उद्भवः प्रकृतिपूरुषयो रजयोरुभययुजोर्भवन्त्यसुभृतो जलबुद्बुदवत् त्वयि त इमे ततो विबुधनामगुणाः परमे अमृत इवार्णवे मधुनिलिल्युरशेषरसाः नृषु तव मायया स्वगतया कुशलं त्वयि सुधियोऽङ्गभेदमनुविधातुमनुप्रभवः कथमनुवर्तिनां भवभयं तव भ्रुकुटी सृजति मुहुर्नृणाम् इह भवच्चरणेषु सुजातभुवो जितहृषीकवायुभिरुदात्तमहत्तुरगैः य इह यतन्त्यमतिलोलमुपायविदो व्यसनशताब्धितारमपहाय गुरोश्चरणम् वणिज इवोच्छ्वसन्त्यकृतकर्णधरा जलधौ स्वजनसुतात्मदारधनधामधराः सुखशान्तिमति त्वयि हि सन्ति नतानि नृणां विभव उद्यति श्रयत आत्मनि सर्वरसे इति सदजानतां मिथुनतो रतये चरतां सुखयति कोन्विहाद्य विजने स्वनिरस्तभगे भुवि पुण्यतीर्थसदनाः हृषयो निविशन्त्यतस्तु भवतः पदाम्बुजं हृदाघभिदम् दधति सकृन्मनस्त्वयि चिदात्मनि नित्यसुखे न पुनरुपासते पुरुषसारहरावसथम् इदमप्यथो वदन्ति चेन्ननु तर्काव्यभिचरन्ति क्वचिन्मृषा च ततो भयदृग्व्यवहितये विकल्पौषितोऽन्वहमन्धपरम्परया भ्रमति भारती च तवोरुवृत्तिभिरूढजवा न यदिदमग्र आसन भविष्यदतो निधनादनिमित्तकमन्तरा त्वयि विभाति मृषैकरसे अत उपगीयते द्रविणजातिविकल्पपथैर्वितथमनोविलासमिदमित्यवयन्ति बुधाः उदगात्पुमाननुगीतगुणाश्च जुषन् भजति सरूपताम् तदनु जहासि जिहासिताम्
अहिरिवत्वचं परमात्तभगां महसि महीयसेष्टगुणोपरिमेयभगः यदि न समुच्चरन्ति यतयोऽपि हृदि कामजडाद्दुरधिगमो सताम् हृदि गतो स्मृतकण्ठमणिः अनुतृप्तयोगिनामभयो भगवन् अनवगतान्तकादनधिरूढपदाद्भवतः तदवगमार्थसितासितयोर्गुणविगुणयोर्न हि देहभृतां सगिरः अनुययुरत्र हंसकुलगीतपरम्परया नतुषावरणा इव रजां शिवान्ति वयसा सह यच्छ्रुतयस्त्वयि सफलं पतन्ति न पतन्ति बन्धनाः इत्येतद्ब्रह्मणः पुत्रा आश्रुत्यात्मानुशासनम् सनन्दनमथानर्चुहृदि ज्ञात्वात्मनो गतिम् इत्यशेषसमाम्नाय पुराणोपनिषद्रसः समुद्धृतः पूर्वजैस्तैर्व्योमाय नमहात्मभिः त्वञ्चैतद्ब्रह्मदायादश्रद्धयात्मानुशासनम् धारयन् भज मे कामं कामानान्निधनं नृणाम् एवं स गुरुणादिष्टो गृहीत्वा श्रद्धयात्मवान् पूर्णः सद्यस्ततो राजन् प्राह वीरव्रतो गुरुम् नारद उवाच नमस्तस्मै भगवते कृष्णायामलमूर्तये यो धाता सर्वभूतानामभयो यस्य ते कलाः श्रीशुक उवाच इत्याद्यमृषिमामन्त्र्य तच्छिष्यांश्चामलात्मकान् ततो गादाश्रमं साक्षात् पितुर्द्वैपायनस्य मे सभाजितो भगवता कृतासनपरिग्रहः तस्मै तद्वर्णयामास नारायणमुखाच्छ्रुतम् तदेतद्वर्णितं राजन् यश्च प्रश्नः कृतस्त्वया येन ब्रह्मण्यनिर्देश्ये निर्गुणेऽपि मनश्चरेत् यो ह्यात्मा जगदादिमध्यनिधनो यो व्यक्तजीवेश्वरो यः सृष्ट्वेदमनुप्रविष्टऋषिणा चक्रे पुनः संहिताम् यं सम्पद्य जहात्यजामनुषयी सुप्तः कुलायं यथातं कैवल्यनिरस्तयोनिमभयं ध्यायेदजस्रं हरिम् राजोवाच सभाजयित्वा बहुधा श्रुतदेवं श्रियः पतिः आगतो द्वारकां भूयः किञ्चकार महामुने श्रीशुक उवाच उपप्लाव्यङ्गतान् पार्थान् गोग्रहे जितकौरवान् शुश्रावतीर्णसमयान् बलेन महतावृतान् सम्प्रहृष्टमनाः कृष्णो महत्या सेनया वृतः सात्यकिं कृतवर्माणमुद्धवं शठसारणौ अभिमन्युञ्च सौभद्रं पुरस्कृत्य महामतिः अक्षौहिण्या पृतनया सहितः सत्यसङ्गरः शङ्खदुन्दुभिर्घोषैर्द्रष्टुं प्रायाद्युधिष्ठिरम् सन्धिमिच्छन् कौरवाणां कुर्वाणं दौत्यमच्युतम् मूढो ग्रहीतुमारेभे विनशिष्णुः सुयोधनः स तत्रानन्तरूपत्वं दर्शयित्वा महाभुजः कृत्वा विभीषिकां घोरां पाण्डवान् पुनराययौ विवृद्धमत्सराः सर्वे राजानो जातमन्यवः युद्धायैवानुयुज्यन्ते न सन्धिमनुकाङ्क्षिणः युधिष्ठिरस्तु धर्मात्मा पुरस्कृत्य जनार्दनम् कुरुक्षेत्रं ययौ राजन् युद्धाय भ्रातृभिः सह अक्षौहिण्या विराटोऽपि मत्स्यराजो महामनाः युधिष्ठिरमनुप्रायात् स पुत्रः कुरुसत्तमा द्रुपदश्च शिखण्डी च धृष्टद्युम्नश्च दुर्जयः अक्षौहिणीभिस्तिसृभिरनुजग्मुर्युधिष्ठिरम् अक्षौहिण्या परिवृतः सात्यकिर्युद्धलालसः नियोगाद्वासुदेवस्य प्रायादनुयुधिष्ठिरम् अक्षौहिण्या परिवृताः कैकेय्याः पञ्चभूभृतः अनुजग्मुर्धर्मपुत्रं राजानं मातृसोदराः धृष्टकेतुस्तदा राजा शैभ्यश्च नरपुङ्गवः
अन्वयातान् नृपश्रेष्ठा वक्षौहिण्या युधिष्ठिरम् ते गत्वा पाण्डवाः सर्वे नारायणपुरोगमाः स्वय्यैरमूषुः कुरुक्षेत्रे प्रतीक्षन्तः सुयोधनम् सुयोधनोऽपि कौरव्यमानी भ्रातृशतैर्वृतः द्रोणभीष्मकृपद्रौणिकर्णबाह्लीकसौबलैः हार्दिक्यसाल्वमद्रेशभगदत्तजयद्रथैः अन्यैश्च राजशार्दूलैर्नानादेशसमुद्भवैः शङ्खदुन्दुभिनिर्घोषैर्भेरीपणवनिस्वनैः पूरयन् ककुभो वीरः प्रययौ कम्पयन् महीम् ते समेत्य कुरुक्षेत्रे राजानो कुरुपाण्डवाः स्यमन्तपञ्चके चक्रुर्व्यूहमुद्यति भास्करे अक्षौहिण्यः कौरवाणामेकादश दुरात्मनाम् सप्तपाण्डुसुतानां च कर्षितानां वने भृशम् तथा व्यूहेष्वनीकेषु तावकेष्वितरेषु च गाण्डीवधन्वा कवची बद्धतूणतलत्रवान् आरूढस्यन्दनः पार्थो दददर्श रिपुवाहिनीम् उपाध्यायान् पितॄन् भ्रातॄन् मातुलान् स्वस्त्रियान् सुतान् शिष्यान् सपौत्रान् दौहित्रान् शालान् सम्बन्धिबान्धवान् दृष्ट्वा निर्वेदमापन्नो हन्तुन्नैवाकरोन्मनः तं विषण्णमनश्चित्तं कृपालुमविघातिनम् प्रबोध्य प्रेरयामास केशवो योगमायया त्यक्तशस्त्राय शान्ताय बन्धून् प्रतिकृपालवे दर्शयामास पार्थाय विश्वरूपं जनार्दनः सम्बोधितः कंसभिदा तथा वासवनन्दनः भूयो जग्राहकोदण्डं युद्धायाच्युतसारथिः प्रारब्धं भारतं युद्धं श्रुत्वा सङ्कर्षणो बली अशक्नुवन् वारयितुं किं करोमीत्यचिन्तयत् प्रवृत्तं भारतं युद्धमवेक्ष्योद्योगविह्वलः तीर्थव्याजेन तत्याज रामः परिचितां भुवम् सेनापतिः पाण्डवानां धृष्टद्युम्नो महारथः गाङ्गेयो धार्तराष्ट्राणां वृद्धः कुरुपितामहः स कुर्वन्नाहवं घोरं निहतो दशमेहनी भारद्वाजं ततो द्रोणं सैनापत्ये सुयोधनः न्ययोजयत्स युयुजे दिवसान् पञ्चभूपते तस्मिन् युध्यति दुर्धर्षे सैन्धवेन दुरात्मना अभिमन्युस्तव पिता निहतो रणमूर्धनि पुत्रशोकाभिसन्तप्तः प्रतिजज्ञे धनञ्जयः जयद्रथं हनिष्यामि श्वो भूत इति भारत तस्यान्निशायां गोविन्दस्त्वारुह्य गरुडं हरिः सुप्तमर्जुनमादाय कैलासमभिजग्मिवान् तत्र गत्वा विरूपाक्षं दृष्ट्वा सम्भाष्यवाञ्छितम् साधयित्वार्जुनस्याशु स्वायोधनमुपाययौ ततो परदिने युद्धमासीद्घोरं जनक्षयः मम्रुर्महीभुजस्तत्र बहवो बाहुशालिनः हतेषु रणदक्षेषु राजपुत्रेष्वनेकशः जयद्रथोऽपि पार्थेन निहतो दिवसात्यये दिनानि पञ्चद्रोणोऽपि कृत्वा युद्धमतन्द्रितः पञ्चमे हनिसन्ध्यायां धृष्टद्युम्नेन पातितः ततः सेनापतिः कर्णो भूत्वा चक्रे महारणम् दिनद्वयान्ते पार्थेन स च सङ्ख्ये निपातितः शल्योऽप्यर्धदिनं कृत्वा सैनापत्यमरिन्दम मध्यन्दिनगते सूर्ये धर्मराजेन पातितः युयुधाते ततो वीरौ गदया दीर्घवैरिणौ भीमदुर्योधनौ कोपात् परस्परवधैषिणौ अष्टादशाक्षौहिणीनां तत्पतीनां च भूभृताम् अष्टादशैर्दिनैरासीदर्धोनैः संशयो महान् राजोवाच
अष्टादशाक्षौहिणीनां तावद्भिर्मायया दिनैः व्यापादनं येन कृतं तस्मै विश्वात्मने नमः। शृण्वतो मे कथास्तस्य चरितानि च सङ्घर्षः वैक्लव्यं विस्मयो भीतिर्वर्धते मे पुनः पुनः। मन्ये प्रायेण पाप्मानं जीर्णं मम दुरत्ययम् इन्द्रियाणि प्रबुद्धानि प्रसन्नं च मनोभृशम्। क्षुतृष्णे च प्रशान्ते मे आत्मा चानन्दनिर्भरः प्रसादात्तव धर्मज्ञकृतार्थोऽहमिहा भवम्। अपि च श्रोतुमिच्छामि किञ्चिदर्थं तपोधन युध्यतः सुहृदो दृष्ट्वा निवारितुमशक्नुवन्। तीर्थं स्नातुं गतो रामः किञ्चकार तपोधन। श्रीशुक उवाच तीर्थाभिषेकव्याजेन मध्यस्थः प्रययौ किल स्नात्वा प्रभासे सन्तर्प्य देवर्षि पितृमानवान्। सरस्वतीं प्रतिस्रोतं ययौ ब्राह्मणसंवृतः पृथूदकं बिन्दुसरस्त्रितकूपं सुदर्शनम्। विशालं ब्रह्मतीर्थं च चक्रं प्राची सरस्वतीम्। यमुनामनुयात्येष गङ्गामनु च भारत। जगामनैमिषं यत्र ऋषयः सत्रमासते तमागतमभिप्रेत्य मुनयो दीर्घसत्रिणः। अभिवन्द्य यथा न्यायं प्रणम्योत्थाय चार्चयन् सोऽर्चितः सपरिवारः कृतासनपरिग्रहः। रोमहर्षणमासीनं शिष्यमैक्षन्महामुनेः प्रत्यवस्थायिनं सूतमकृतप्रह्वणाञ्जलिम्। अध्यासीनं च तान् विप्रांश्चुकोपोद्वीक्ष्य माधवः। कस्मादसाविमान् विप्रानध्यास्ते प्रतिलोमजः धर्मपालांस्तथैवास्मान् वधमर्हति दुर्मदः। ऋषेर्भगवतो भूत्वा शिष्योऽधीत्य बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः। अदान्तस्या विनीतस्य वृथा पण्डितमानिनः न गुणाय भवन्त्यस्य नटस्येवाजितात्मनः। एतदर्थो हि लोकेऽस्मिन्नवतारो मया कृतः वध्या मे धर्मध्वजिनस्ते हि पातकिनोऽधिकाः। एतावदुक्त्वा भगवान् निवृत्तो सद्वधादपि भावित्वात्तङ्कुशाग्रेण करस्थेनाहनत्प्रभुः। हाहेति वादिनः सर्वे ऋषयः खिन्नमानसाः ऊचुः सङ्कर्षणं देवमधर्मस्ते कृतः प्रभो। अस्य ब्रह्मासनं दत्तमस्माभिर्यदुनन्दन आयुश्चास्याक्षयन्तावद्यावत्सत्रं समाप्यते। अजानते वाचरितं त्वया ब्रह्मवधो यथा योगेश्वरस्य भवतो नाम्ना यो विनियामकः। यद्येतद्ब्रह्महत्याया पावनं लोकपावन चरिष्यति भवान् लोकसङ्ग्रहन्नान्यचोदितः। बलभद्र उवाच चरिष्ये वधनिर्वेशं लोकानुग्रहकाम्यया नियमः प्रथमे कल्पे यावान् स तु विधीयताम्। दीर्घमायुर्व्रतं तस्य सत्त्वमिन्द्रियमेव च आशासितं यद्यदुत साधये योगमायया। ऋषय ऊचुः अस्त्रस्य तव वीर्यस्य मृत्योरस्माकमेव च यथा भवेद्वचः सत्यं तथा राम विधीयताम्। बलभद्र उवाच आत्मा वै पुत्र उत्पन्न इति वेदानुशासनम् तस्मादस्य भवेद्वक्ता आयुरिन्द्रियवीर्यवान्। किं वः कामो मुनिश्रेष्ठा ब्रूताहङ्करवाणि तत् अजानतश्चापचितिं यथा मे बुध्यतां बुधाः। ऋषय ऊचुः इल्वलस्य सुतो घोरो वल्वलो नाम दानवः स दूषयति नः सर्वान् सत्रमेत्य च पर्वणि। तं पापं जहिदाशार्ह तत्र शुश्रूषणं परम्
पूयशोणितविण्मूत्रसुरामांसाभिवर्षिणम् ततश्च भारतं वर्षं परीत्य सुसमाहितः चरित्वा 12 मासान् तीर्थस्नायी विशुध्यसे। श्रीशुक उवाच ततः पर्वण्युपावृत्ते प्रचण्डः पांसुवर्षणः भीमो वायुरभूद्राजन् पूयगन्धश्च सर्वशः ततो मेध्यमयं वर्षं बल्वलेन विनिर्मितम् अभवद्यज्ञशालायां सोऽप्यदृश्यत शूलधृक् तं विलोक्य बृहत्कायं भिन्नाञ्जनचयोपमम् तप्तताम्रशिखाश्मश्रुदंष्ट्रोघ्रुभ्रुकुटीमुखम् सस्मारमुसलं रामः परसैन्यविमर्दनम् हलं च दैत्यदमनन्तौ तूर्णमुपतस्थतुः तमाकृष्य हलाग्रेण बल्वलं गगनेचरम् मुसलेनाहनत्क्रुद्धो मूर्ध्नि ब्रह्मद्रुहं बलः सोपतद्बलनिर्भिन्नललाटोऽसृक्समुत्सृजन् मुञ्चन्नार्तस्वरं शैलो यथा वज्रहतोऽसुरः संस्तुत्य मुनयो रामं प्रयुज्यापि तथाशिषः अभ्यषिञ्चन्महार्हाभिर्वृत्रघ्नं विबुधा यथा वैजयन्तीं ददुर्मालां श्रीधामाम्लानपङ्कजाम् रामाय वाससी दिव्ये दिव्यान्याभरणानि च अथ तैरभ्यनुज्ञातः कौशिकीमेत्यब्राह्मणैः स्नात्वा सरोवरमगाद्यतः सरयुरास्रवत् स्रोतेन सरयूं प्रायात् प्रयागमुपगम्य सः स्नात्वा सन्तर्प्य देवादीन् जगामपुलहाश्रमम् गोमतीं गण्डकीं स्नात्वा विपाशां शोणमाप्लुतः गयां गत्वा पितॄनिष्ट्वा गङ्गासागरसङ्गमम् उपस्पृश्य महेन्द्राद्रौ रामं दृष्ट्वाभिवन्द्यतम् सप्तगोदावरीं वेणीं पम्पां भीमरथीं तथा स्कन्दं दृष्ट्वा ययौ रामः श्रीशैलं गिरिशालयम् द्रुमिलेषु महापुण्यं दृष्ट्वा द्रिं वेङ्कटं प्रभुः कामकोष्ठीं पुरीं काञ्चीं कावेरीं च सरिद्वराम् श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितो हरिः वृषभाद्रिं हरेः क्षेत्रं दक्षिणां मधुरां तथा समुद्रसेतुमगमन्महापातकनाशनम् तत्रायुतमदाद्धेनूर्ब्राह्मणेभ्यो हलायुधः कृतमालां ताम्रपर्णीं मलयं च कुलाचलम् तथागस्त्यं समासीनं नमस्कृत्याभिवाद्य च योजितस्तेन चाशीर्भिरनुज्ञातो गतोर्णवम् दक्षिणं तत्र कन्याख्यान् दुर्गान् देवीन् ददर्श सः ततः फल्गुनमासाद्य पञ्चाप्सरमनुत्तमम् विष्णुः सन्निहितो यत्र स्नात्वा स्पर्शद्गवायुतम् स्यानन्दूरं हरे स्थानं यत्र सन्निहितो हरिः ततोऽतिव्रज्य भगवान् केरलादींस्त्रिगर्तकान् गोकर्णाख्यं शिवक्षेत्रं सान्निध्यं यत्र धूर्जटेः तत्र द्वैपायनं दृष्ट्वा शूर्पाकारमगाद्बलः तापीं पयोष्णीं निर्विन्ध्यामुपस्पृश्याथ दण्डकम् प्रविश्य रेवामगमद्यत्र माहिष्मतीपुरी अनुतीर्थमुपस्पृश्य प्रभासं पुनरागमत् श्रुत्वा द्विजैस्तु कथितं कुरु पाण्डवसंयुगम् सर्वराजन्यनिधनं भारमेतद्धृतं भुवः स भीमदुर्योधनयोर्गदाभ्यां युध्यतोरणम् वारयिष्यन् विशसनं जगाम यदुनन्दनः युधिष्ठिरस्तु तं दृष्ट्वा यमौ कृष्णार्जुनावपि अभिवन्द्याभवं स्तूष्णीं किं विवक्षुरिहागतः गदापाणि उभौ दृष्ट्वा संरब्धौ विजयेशिणौ मण्डलानि विचित्राणि चरन्ताविदमब्रवीत् युवान् तुल्यबलौ वीरौ हे राजन् हे वृकोदर
एकं प्राणाधिकं मन्य उतैकं शिक्षयाधिकम् तस्मादेकतरस्येह युवयोः समवीर्ययोः न लक्ष्यते जयोन्यो वा विरमत्वफलो रणः न तद्वाक्यं जगृहतुर्बद्धवैरौ नृपार्थवत् अनुस्मरन्तावन्योन्यं दुरुक्तं दुष्कृतानि च दिष्टं तदनुमन्वानो रामो द्वारवतीं ययौ उग्रसेनादिभिः प्रीतैर्ज्ञातिभिः समुपागतः ईदृग्विधान्यसङ्ख्यानि बलस्य बलशालिनः अनन्तस्या प्रेमयस्य कर्माण्यद्भुतकर्मणः शृण्वन् गृणंश्च तद्भक्त्या विष्णोः सदयितो भवेत्। श्रीशुक उवाच भगवानपि गोविन्दः साधयित्वा स्ववाञ्छितं सुयोधने महाबाहौ निहते गदयारणे विसृज्यायोधनं शून्यं प्रयातुमुपचक्रमे कृपश्च कृतवर्मा च द्रौणिश्च रथिनां वरः अवशिष्टा महात्मानः सुयोधनबले त्रयः पञ्चपाण्डुसुता वीराः सात्यकिश्च महाबलः वैश्यापुत्रो युयुत्सुश्च शिष्टाः कृष्णपुरोगमाः तान् पुरस्कृत्य गोविन्दो मुनिवृद्धसमन्वितः जगामहास्तिनपुरं धृतराष्ट्रं प्रसादितुम् गान्धारीं धृतराष्ट्रं च विदुरं च महामतिं प्रसाद्य पाण्डवान् स्वे स्वे राज्ये संस्थाप्य यत्नतः स्तूयमानो मुनिगणैः सूतमागधवन्दिभिः अनुयातः पाण्डुपुत्रैः प्रेमबाष्पाविलेक्षणैः ताननुज्ञाप्य सोत्कण्ठान् रथेनादित्यवर्चसा शङ्खदुन्दुभिनिर्घोषैर्वेदमङ्गलनिस्वनैः पुण्याहमन्त्रघोषैश्च द्वारकां प्रययौ हरिः विचित्रतोरणां रम्याञ्चलत्कदलिकाकुलाम् अलङ्कृतां पौरजनैः सिक्तसंसृष्टभूतलाम् उपस्थितः पौरजनैः पालिकाङ्कुरधारिभिः योषिद्भिर्वारमुख्याभिर्भूषिताभिश्च भूषणैः वहद्भिर्दीपमुकुरकलशस्रक्फलाक्षतान् उपस्थितो ब्राह्मणैश्च पुत्रैः पौत्रैः सहानुजैः प्रविवेशपुरीं दिव्यान् दिवसे पूजितो हरिः सप्रविश्य सभां दिव्यां सुधर्मां लोकविश्रुताम् आहुकं वसुदेवं च रामं चैवाभ्यवादयत् प्रणम्य मातरो विश्वाः काञ्चने परमासने उपविश्य यथा जोषं पूजितो यदुपुङ्गवैः रराजरजनीनाथो यथा ग्रहगणैर्दिवि हतावशिष्टैर्भूपालैस्तत्पुत्रैश्च महाबलैः अभिषिक्तैर्यथास्थानं सेव्यमानो दिवानिशम् अवतीर्णमहाभारां विश्वां विश्वान्तरो हरिः धर्मराजं पुरस्कृत्य धर्मेणैवान्वशासत। राजोवाच भगवन्यानि चान्यानि मुकुन्दस्य महात्मनः वीर्याण्यनन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो को नु श्रुत्वा सकृद्ब्रह्मन्नुत्तमश्लोकसत्कथाम् विरमेत विशेषज्ञो विषण्णः काममार्गणैः सावागनन्तस्य गुणान् गृणीते करौ च तत्कर्म करौ मनश्च स्मरेद्वसन्तं स्थिरजङ्गमेषु शृणोति तत्पुण्यकथाः सकर्णः शिरस्तु तस्यो भयलिङ्गमानमेत्तदेव यत्पश्यति तद्धि चक्षुः अङ्गानि विष्णोरथ तज्जनानां पादोदकं यानि भजन्ति नित्यम्। सूत उवाच विष्णुरातेन सम्पृष्टो भगवान् बादरायणिः वासुदेवे भगवति निमग्नहृदयोऽब्रवीत्। श्रीशुक उवाच कृष्णस्यासीत् सखा कश्चिद्ब्राह्मणो ब्रह्मवित्तमः विरक्त इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः यदृच्छयोपपन्नेन वर्तमानो गृहाश्रमी
तस्य भार्या कुचेलस्य क्षुत्क्षामा च तथाविधा। पतिव्रता पतिं प्राहं लायता वदनेन सा, दरिद्रं साध्व्यशनया वेपमानाभिगम्य च। ननु ब्रह्मन् भगवतः सखा साक्षात् श्रियः पतिः, ब्रह्मण्यश्च शरण्यश्च भगवान् सात्वतर्षभः। तमुपैहि महाभागसाधूनां च परायणम्, दास्यति द्रविणं भूरि सीदते ते कुटुम्बिने। आस्ते धुना द्वारवत्यां भोजवृष्ण्यन्धकेश्वरः, स्मरतः पादयुगलमात्मानमपि यच्छति। किं वर्थकामान् भजतो नान्यमिष्टं जगद्गुरुः, स एवं भार्यया विप्रो बहुशः प्रार्थितो विभुः। अयं हि परमो लाभ उत्तमश्लोकदर्शनम्, इति सञ्चिन्त्य मनसा गमनाय मनोदधे। अप्यस्त्युपायनं किञ्चित् गृहे कल्याणि दीयताम्, याचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान्। चैलखण्डेन तान् बद्ध्वा भर्त्रे प्रादादुपायनम्, सतानादाय विप्राग्रः प्रययौ द्वारकां किल। कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन्, त्रीणि गुल्मान्यतीयाय तिस्रः कक्ष्याश्च सद्विजः। विप्रो गम्यान्धवृष्णीनां गृहेष्वच्युतधर्मिणां, गृहाणि व्यष्टसाहस्रमहिषीणां हरेर्द्विजः। विवेशैकतमं श्रीमद्ब्रह्मानन्दं गतो यथा, तं विलोक्याच्युतो दूरात् प्रियापर्यङ्क आश्रितः। सहसोत्थाय चाभ्येत्य दोर्भ्यां पर्यग्रहीन्मुदा, सख्युः प्रियस्य विप्रर्षे रङ्गसङ्गातिनिर्वृतः। प्रीतो ह्यमुञ्चदब्बिन्दून्नेत्राभ्यां पुष्करे क्षणः, अथोपवेश्य पर्यङ्के स्वयं सख्युः समर्हणम्। उपहृत्यावनिज्यास्य पादौ पादावने जनीः, अग्रहीच्छिरसा राजन् भगवाल्लोकपावनः। व्यलिम्पद्दिव्यगन्धेन चन्दनागरुकुङ्कुमैः, धूपैः सुरभिर्मित्रं प्रदीपावलिभिर्मुदा। अर्चित्वा वेद्यताम्बूलङ्गां च स्वागतमब्रवीत्, कुचेलं मलिनं क्षामं द्विजन्धमनि सन्ततम्। देवी पर्यचरच्छैब्या चामरव्यजनेन वै, अन्तःपुरजनो दृष्ट्वा कृष्णेनामलकीर्तिना। विस्मितो भूत्स विप्राग्रमवधूतं सभाजितम्, किमनेन कृतं पुण्यमवधूतेन भिक्षुणा। श्रियाहीनेन लोकेऽस्मिन् गर्हितेनावमेन च, योऽसौ त्रिलोकगुरुणा श्रीनिवासेन संभृतः। पर्यङ्कस्थां श्रियं हित्वा परिष्वक्तोऽग्रजो यथा, कथयाञ्चक्रतुर्गाथां पूर्वां गुरुकुले सताम्। आत्मनोल्लसितौ राजन् करौ गृह्य परस्परम्, अपि ब्रह्मन् गुरुकुलाद् भवता लब्धदक्षिणात्। समावृत्तेन धर्मज्ञा भार्योढा सदृशी न वा, प्रायो गृहेषु ते चित्तमकामविहतं तथा। नैवातिप्रीयते तद्वद्धनेषु विदितं हि मे, केचित् कुर्वन्ति कर्माणि कामैरहतचेतसः। त्यजन्तः प्रकृतिं दैवीं यथाहं लोकसङ्ग्रहः। कच्चिद्गुरुकुलावासं ब्रह्मन् स्मरसि नौ यतः, द्विजो विज्ञाय विज्ञेयं तमसः पारमश्नुते। स वै सत्कर्मणां साक्षाद्विजातेरिह सम्भवः, आद्यो गुरुर्ह्याश्रमिणां यथाहं ज्ञानदो गुरुः। ते त्वर्थको विदा ब्रह्मन् वर्णाश्रमवतामिह, ये मया गुरुणा वाचा तरन्त्यञ्जो भवार्णवम्। नाहमिज्या प्रजातिभ्यां तपसोपशमेन वा, तुष्येयं सर्वभूतात्मा गुरुशुश्रूषया यथा। अपि न स्मर्यतां ब्रह्मन् वृत्तं निवसतां गुरौ,
गुरुदारैश्चोदितानामिन्धनानयने क्वचित् प्रविष्टानां महारण्यमपर्तौ सुमहद्विज वातवर्षमभूत्तीव्रन्निष्ठुरास्तनयित्नवः सूर्यश्चास्तङ्गतस्तावत्तमसा संवृता दिशः निम्नं कूलञ्जलौघेन न प्राज्ञायत किञ्चन वयं भृशन्तत्र महानिलाम्बुभिर्निहन्यमाना मुहुरम्बुसम्प्लवे दिशो विदन्तोऽथ परस्परं वने गृहीतहस्ता परिबभ्रमतुराः एतद्विदित्वा उदिते रवौ सान्दीपनिर्गुरुः अन्वेषमाणो नः शिष्यानार्योपश्यन्नरूरुदत् अहो मे पुत्रकायूयमस्मदर्थेति दुःखिताः आत्मा हि प्राणिनां प्रेष्ठस्तमनादृत्य मत्पराः यदेव हि सच्छिष्यैः कर्तव्यं गुरुनिष्कृतम् यद्वै विशुद्धभावेन सर्वार्थात्मार्पणं गुरौ सन्तुष्टोऽहं द्विजश्रेष्ठाः सत्याः सन्तु मनोरथाः छन्दांस्य यातयामानि भवन्तीह परत्र च इत्थं विधान्यनेकानि वसतां गुरुवेश्मसु गुरोरनुग्रहेणैव पुमान् पूर्णः प्रशान्तये ब्राह्मण उवाच किमस्माभिरनिर्वृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासो गुरावभूत् यस्य छन्दोमयं ब्रह्मदेह आवापनं विभो योऽयं स तस्य गुरुषु वासोऽत्यन्तविडम्बनम् श्रीशुक उवाच स इत्थं द्विजमुख्येन सह सङ्कथयन् हरिः सर्वभूतमनोभिज्ञस्मयमान उवाच तम् ब्रह्मण्यो ब्राह्मणं कृष्णो भगवान् प्रहसन्निव प्रेम्णा निरीक्षणेनैव प्रेक्षन् खलु सतां पतिः श्रीभगवानुवाच किमुपायनमानीतं ब्रह्मन्मे भवता गृहात् अल्पमप्याहृतं भक्तैः प्रेम्णा भूर्येव मे भवेत् भूर्यप्यभक्तोपहृतं न मे तोषाय कल्पते पत्रं पुष्पं फलन्तोऽयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतमश्नामि प्रयतात्मनः इत्युक्तोऽपि द्विजस्तस्मै व्रीडितः पतये श्रियः पृथुकप्रसृतिं राजन्न प्रायच्छदवाङ्मुखः सर्वभूतात्मदृक्साक्षात् तस्यागमनकारणम् विज्ञाय चिन्तयन्नायं श्रीकामो मा भजत्पुरा पत्न्याः पतिव्रतायास्तु सखा प्रियचिकीर्षया प्राप्तो मामस्य दास्यामि सम्पदो मर्त्यदुर्लभाः इत्थं विचिन्त्य वसनाच्चीरबद्धान् द्विजन्मनः स्वयं जहार किमिदमिति पृथुकतण्डुलान् एकमुष्टिं सकृज्जग्ध्वा द्वितीयं जग्धुमाददे तावच्छ्रीर्जगृहे हस्तं सत्वरा परमेष्ठिनः एतावतालं सर्वात्मन् सर्वसम्पत्समृद्धये अस्मिन् लोके तथा मुष्मिन् पुंसस्त्वत्तोषकारणम् ब्राह्मणस्तान्तु रजनीमुषित्वाच्युतमन्दिरे भुक्त्वा पीत्वा सुखं सुप्त्वा मेन आत्मानमिन्द्रवत् श्वोभूते विश्वभावेन स्वसखेनाभिवन्दितः जगामस्वालयन्तातपथ्यनुव्रज्यनन्दितः स चालब्ध्वा धनं सख्युर्न च याचितवान् स्वयं स्वगृहान् व्रीडितो गच्छन्महद्दर्शननिर्वृतः अहो ब्रह्मण्यदेवस्य दृष्टा ब्रह्मण्यता मया यद्दरिद्रतमो लक्ष्मीमाश्लिष्टो बिभ्रतो रसि क्वाहं दरिद्रः पापीयान् क्व कृष्णः श्रीनिकेतनः ब्रह्मबन्धुरिति स्माहं बाहुभ्यां परिरम्भितः निवासितः प्रियाजुष्टे पर्यङ्के भ्रातरो यथा महिष्या वीजितः श्रान्तो बालव्यजनहस्तया शुश्रूषया परमया पादसंवहनादिभिः
पूजितो देवदेवेन विप्रदेवेन देववत् स्वर्गापवर्गयोः पुंसां रसायान् दिवि सम्पदाम् सर्वासामपि सिद्धीनां मूलं तच्चरणार्चनम् अधनोऽयं धनं प्राप्यमाद्यन्नुच्चैर्न मां स्मरेत् इति कारुणिको नूनं धनं मे भूरिना ददात् इति तच्चित्तगत्यान्तः प्राप्तो निजगृहान्तिकम् सूर्यानलेन्दुसङ्काशैर्विमानैः सर्वतो वृतम् विचित्रोपवनोद्यानैः कूजद्विजकुलाकुलैः प्रोत्फुल्लकुमुदाम्भोजकल्हारोत्पलवारिभिः जुष्टं स्वलङ्कृतैः पुंभिस्त्रीभिश्च हरिणाक्षिभिः किमिदं कस्य वा स्थानं कथं तदिदमित्यभूत् एवं मीमांसमानन्तन्नरनार्योमरप्रभाः प्रत्यगृह्णन्महाभागं गीतवाद्येन भूयसा पतिमागतमाकर्ण्यपत्न्युद्धर्षाच्च सम्भ्रमात् निश्चक्रामगृहात् तूर्णं रूपिणी श्रीरिवालयात् पतिव्रता पतिं दृष्ट्वा प्रेमोत्कण्ठाश्रुलोचना मीलिताख्यनमद्बुद्ध्या मनसा परिषस्वजे पत्नीं वीक्ष्य प्रस्फुरन्तीं देवीं वैमानिकीमिव दासीनां निष्ककण्ठीनां मध्ये भान्तीं सुविस्मितः प्रीतस्वयन्तया युक्तः प्रविष्टो निजमन्दिरम् मणिस्तम्भशतोपेतं महेन्द्रभवनं यथा पयःफेननिभाशय्यादान्तारुग्मपरिच्छदाः पर्यङ्का हेमदण्डानि चामरव्यजनानि च आसनानि च हैमानि स्रग्वस्त्राभरणानि च मुक्तादामविलम्बीनि वितानानि द्युमन्ति च स्वच्छस्फटिककुड्येषु महामरकतेषु च रत्नदीपान् भ्राजमानान् ललनारत्नसंयुतान् विलोक्य ब्राह्मणस्तत्र समृद्धिं सर्वसम्पदां तर्कयामास निर्व्यग्रः स्वसमृद्धिमहैतुकीम् नूनं बतैतन्मम दुर्भगस्य शश्वद्दरिद्रस्य समृद्धिहेतुः महाविभूतेरवलोकतोऽन्यन्नैवोपपद्येत यदुत्तमस्य नन्वब्रुवाणो दिशतेशमक्षयं व्याचिष्णवे भूर्यपि भूरितेजाः पर्जन्यवन्नः स्वयमीक्षमाणो दाशार्हकाणां वृषभः सखा मे भक्ताय चित्रा भगवान् हि सम्पदो राज्यं विभूतिर्न समर्पयत्यजः अदीर्घबोधाय विचक्षणः स्वयं पश्यन्निपातं धनिनां मदोद्भवम् इत्थं व्यवसितो बुद्ध्या भक्त्यातीव जनार्दने विषयाञ्जायया त्यक्त्वा बुभुजेनातिलम्पटः तस्य वै देवदेवस्य हरेर्यज्ञपतेः प्रभोः ब्राह्मणाः प्रभवो दैवन्न तेभ्यो विद्यते परम् एवं स विप्रो भगवत्सुहृत्तदा दृष्ट्वा स्वभक्तैरजितं पराजितं तद्ध्यानवेगोद्ग्रथितात्मबन्धनस्तद्धामलेभे चिरतः सतां पतेः एवं ब्रह्मण्यदेवस्य श्रुत्वा ब्रह्मण्यतान्नरः लब्धभावो भगवति कर्मबन्धात् प्रमुच्यते श्रीशुक उवाच कदाचिद्वाजिमेधेन यष्टुमुद्यम्य केशवः महीं प्रदक्षिणीकर्तुं प्राहिणोत्प्रोक्षितं हयम् हार्दिक्यं कृतवर्माणं युयुधानं च सात्यकिम् चारुदेष्णं सुदेष्णं च प्रद्युम्नं साम्बमेव च अंशुमन्तं सुभानुं च बहुसैन्याश्च यादवान् रक्षणार्थं तुरङ्गस्य प्राहिणोद्यदुनन्दनः ते वै प्रदक्षिणं कृत्वा वसुधां प्रोक्षितं हयम् उपानिन्युरदीर्घेण कालेन भरतर्षभ यष्टुकामं हरिं श्रुत्वा हयमेधेन भारत आजग्मुर्दीर्घतपसो मुनयः संशितव्रताः होतारं च तथा ध्वर्युमुद्गातारं च केशवः
कल्पयित्वा यथा न्यायं तथा न्यानपि ऋत्विजः ऋषिभिर्ब्राह्मणश्रेष्ठैर्यज्ञविद्याविचक्षणैः दीक्षां प्रपेदे भगवान् कृतपुण्याः मङ्गलः तमुपास्तुं महीपाला नानाजनपदेश्वराः आजग्मुर्देवसङ्काशाः किरीटमुकुटोज्ज्वलाः पाण्डवाश्च महीपाला यज्ञदर्शनमिच्छवः आहूता वासुदेवेन द्वारकामाययुर्नृप तस्मिंस्तथा वर्तमाने हयमेधमहोत्सवे आसंस्तृप्ता द्विजा भोज्यवस्त्रगो भूमिकाञ्चनैः दीक्षां प्रविश्य गोविन्दः कामैस्तर्पयति द्विजान् भुञ्जानेषु द्विजाग्रेषु प्रत्यगृह्णात्सु वाञ्छितम् आसीनेषु यथा योगं भूपालेषु समन्ततः वदत्सु मा शब्द इति वेत्र झर्झरपाणिषु तृणमूलधरः कश्चिद्ब्राह्मणोऽभ्येत्य सत्वरः चुक्रोश आर्त उद्बाहुर्यज्ञवाटमुखे स्थितः क्षुत्क्षामकण्ठः शुष्कास्यो गलद्बाष्पाकुलेक्षणः इदं चोवाच विलपन्नातुरो दीनमानसः ब्रह्मद्विषः शठधियो लुब्धस्य विषयात्मनः क्षत्रबन्धोः कर्मदोषात् पञ्चत्वं मे गताः सुताः हिंसाविहारं नृपतिं दुःशीलमजितेन्द्रियम् प्रजा भजन्त्यः सीदन्ति दरिद्रा नित्यदुःखिताः एवं द्वितीयं विप्रर्षिस्तृतीयं त्वेवमेव च इत्युक्त्वा स पुनश्चैव चुक्रोशभृशदुःखितः तदा कर्ण्यार्जुनो मानी समुत्थाय वरासनात् अपृच्छत् स्वयमासाद्य ब्राह्मणं केशवान्तिकात् किमासन्नर्भका ब्रह्मंस्तव केनासि दुःखितः ब्रूहि तत्त्वमशेषेण त्वामद्य सुखयाम्यहम् इत्युक्तो ब्राह्मणः प्राह जातो जातोर्भको मम नीयते तात केनापि तत्क्षणे सूतिकागृहात् तदा कर्ण्यार्जुनः प्राह स्मयमान इव द्विजम् किं ब्राह्मणत्वन्निवासे इह नास्ति धनुर्धरः राजन्यबन्धोरेते वै ब्राह्मणाः सत्रमासते धनदारात्मजैर्भृत्या यत्र शोचन्ति ब्राह्मणाः ते वै राजन्यवेषेण नटा जीवन्त्यसुम्भराः अहं प्रजा वै रक्षिष्ये भगवन् दीनयोरिह अनिस्तीर्णप्रतिज्ञोऽग्निं प्रवेक्ष्ये हतकल्मषः ब्राह्मण उवाच सङ्कर्षणो वासुदेवः प्रद्युम्नो धन्विनां वरः अनिरुद्धो प्रतिरथो न त्रातुं शक्नुवन्ति यत् तत्कथन्नु भवान् कर्म दुष्करं जगदीश्वरैः चिकीर्षतीह बालिष्यात् तन्न श्रद्दध्महे वयम् अर्जुन उवाच नाहं सङ्कर्षणो ब्रह्मन्न कृष्णः कार्ष्णिरेव च अहं धनञ्जयो नाम गाण्डीवं पश्य कार्मुकम् मावमं स्था मम ब्रह्मन् वीर्यं त्र्यम्बकतोषणम् मृत्युं विजित्य प्रधनेऽप्यानयिष्ये तव प्रजाः इति विस्रम्भयित्वा तं कृष्णमाहार्जुनो नृप अनुज्ञान् देहि भगवन् ब्राह्मणार्थे प्रयास्यतः यजतां वाजिमेधेन भवानेभिर्महात्मभिः इति ब्रुवन्तं बीभत्सुमनुज्ञां प्रेप्सुमच्युतः बद्धतूणं सगाण्डीवं स्मयमानो ब्रवीद्वचः श्रीभगवानुवाच अहमेवागमिष्यामि न त्वया शक्यतेऽर्जुन तमसाधारणं भूतं मन्ये येन हतोर्भकः अर्जुन उवाच सलोकपालो देवेन्द्रः खाण्डवे विजितो मया किरातरूपी युद्धेन तोषितश्च त्र्यम्बकः निवातकवचाश्चैव वासवेनापि दुर्जयाः
मयैव निहताः सङ्ख्ये ये हिरण्यपुरवासिनः तेभ्योऽधिकतरं भूतं किन्नु दानवसूदन विभीषयसि मां कस्मादनुज्ञान् देहि साम्प्रतम्। श्रीशुक उवाच इत्युक्तः प्रददौ कृष्णस्त्वनुज्ञां सव्यसाचिने निर्ययौ यज्ञशालायाः सगृहीतशरासनः रथमास्थाय विपुलं समुच्छ्रितकपिध्वजम् अग्रे ब्राह्मणमारोप्य तद्ग्राममभितो ययौ तत्र गत्वा प्रविष्टायान् तत्पत्न्यां सूतिकागृहम् ब्राह्मणं प्राह बीभत्सुरवरोप्य रथान् नृप। अर्जुन उवाच याहि स्वभवनं ब्रह्मन्न भयं तव सर्वतः दत्तं मयाद्य तद्भीतां पत्नीमाश्वासयाशु ते इति विस्रम्भितो विप्रः फल्गुनेन परन्तप जगामस्वगृहे प्रीत्या पार्थवीर्यन्निशम्य तत् प्रसूतिकाल आसन्ने भार्याया द्विजसत्तमः प्रोवाच द्रुतमभ्येत्य पार्थं शस्त्रभृतां वरम्। ब्राह्मण उवाच एहि पार्थ महाबाहो यत्तो भवयुधां वर अत्र पूर्वकृतानां हि पौरुषाणां निदर्शनम्। श्रीशुक उवाच इत्युक्तो रथमारुह्य सज्जं कृत्वा तु गाण्डिवम् त्वरं जगाम बीभत्सुः सूतिका भवनान्तिकम् ब्राह्मणोऽपि प्रविश्याह मुहूर्ते सूतिकागृहे गते तु पाहि पाहीति मृत्योरर्जुनमातुरः स उपस्पृश्य शुच्यम्भो नमस्कृत्य महेश्वरम् दिव्यास्त्राणि च संस्मृत्य सज्जं गाण्डीवमाददे न्यरुणत्सूतिकागारं शरैर्नानास्त्रयोजितैः तिर्यगूर्ध्वमधः पार्थश्चकार शरपञ्जरम् ततः कुमारः सञ्जातो विप्रपत्न्या रुदन्मुहुः सद्यो दर्शनमापेदे सशरीरो विहाय सा तदाह विप्रो विजयं विनिन्दन् कृष्णसन्निधौ मौढ्याद्यस्य तवाहं वै श्रद्दधे क्लीबकत्थनम् न प्रद्युम्नो निरुद्धो वा न रामो न च केशवः यस्य शेकुः परित्रातुं कोऽन्यस्तदधिकेश्वरः धिगर्जुनं वृथा वाचन्धिगात्मश्लाघिनो धनुः दैवोपसृष्टयोर्मौढ्यादानिनीशति दुर्मतिः एवं शपति विप्रर्षौ विद्यामास्थाय फल्गुनः ययौ संयमनीमाशु यत्रास्ते भगवान् यमः विप्रापत्यमचक्षाणस्तत ऐन्द्रीमगात्पुरम् आग्नेयीन्नैऋतीं सौम्यां वायव्यां वारुणीमथ रसातलन्नागपुरन्धिष्ण्यान्यन्यान्युदायुधः ततो लब्धद्विजसुतो ह्यनिस्तीर्णप्रतिश्रुतः अग्निं विविक्षुः कृष्णेन प्रत्युक्तः प्रतिषेधता दर्शयेद्विजसूनूंस्ते मावध्यात्मानमात्मना एतेन कीर्तिं विमलां मानुष्यं स्थापयिष्यसि इति सम्भाष्य भगवानर्जुनं समहेश्वरः सहैव रथमास्थाय प्राचीन् दिशमवीविशत् सप्तद्वीपान् सप्तसिन्धून् सप्तगिरीनथ लोकालोकं तथातीत्य विवेश सुमहत्तमः तत्राश्वाश्शैब्यसुग्रीवमेघपुष्पबलाहकाः तमसा भ्रष्टगतयो बभूवुर्भरतर्षभ तद्दृष्ट्वा भगवान् कृष्णो महायोगेश्वरेश्वरः सहस्रादित्यसङ्काशं स्वचक्रं प्राहिणोत्पुरः तमस्सु घोरं गगनच्छदं महद्विदारयद्भूरितरेण रोचिषा मनोजवन्निर्विविशे सुदर्शनं गुणच्युतो रामशरो यथा चमूः द्वारेण चक्रानुपथे यदुत्तमं परात्परं ज्योतिरनन्तपारम् समश्नुवानं प्रसमीक्ष्य फल्गुनः प्रदीपिताक्षः पिदधे क्षिणी उभे
ततः प्रविष्टः सलिलन्नभस्वता बलीयसैजद्बृहदूर्मिभीषणम् तत्राद्भुतं वै भवनन्द्युमत्तमं भ्राजन्मणिस्तम्भसहस्रशोभितम् तस्मिन्महाभीममनन्तमद्भुतं सहस्रमूर्धन्यफणामणिद्युतिम् विभ्राजमानं द्विगुणे क्षणोल्बणं सिताम्बराभं शितिकण्ठजिह्मगम् ददर्श तद्भोगसुखासनं विभुं महानुभावं पुरुषोत्तमोत्तमम् सान्द्राम्बुदाभं सुपिशङ्गवाससं प्रसन्नवक्त्रं रुचिरस्मितेक्षणम् महामणिव्रातकिरीटकुण्डलत्विषा परिष्वक्तसहस्रकुन्तलम् प्रलम्बचार्वष्टभुजं सकौस्तुभं श्रीवत्सलक्ष्मं वनमालयावृतम् सुनन्दनन्दप्रमुखैश्च पार्षदैश्चक्रादिभिर्मूर्तिधरैर्निजायुधैः पुष्ट्या श्रिया कीर्त्यजयाखिलर्द्धिभिर्निषेव्यमाणं परमेष्ठिनां पतिम् ववन्दात्मानमनन्तमच्युतो जिष्णुश्च तद्दर्शनजातसाध्वसः स चाह भूमा परमेष्ठिनां प्रभुर्बद्धाञ्जलिं सस्मितपूर्वया गिरा द्विजात्मजास्ते युवयोर्दिदृक्षया मयोपनीता भुवि धर्मगुप्तये कलावतीर्णोऽस्य वनेर्भरासुरान् हत्वेह भूयस्त्वरयैः मेन्तिकम् पूर्णकामावपि युवान् नरनारायणावृषी धर्ममाचरतां स्थित्यै वृषभौ लोकसङ्ग्रहम् इत्यादिष्टौ भगवता तौ कृष्णौ परमेष्ठिना ओमित्यानन्दभूमानमादाय द्विजदारकान् न्यवर्ततां स्वकन्धाम सम्प्रहृष्टौ यथागतम् विप्राय ददतुः पुत्रान् यथा रूपं प्रसूयताम् निशाम्य वैष्णवन् धाम पार्थः परमविस्मितः यत्किञ्चित् पौरुषं पुंसां मेने कृष्णानुकम्पितम् तदा प्रविश्य गोविन्दो यज्ञवाटं पुनः स्वयं पूर्णं पुरोहितैर्विप्रैरत्विग्भिः क्षत्रियर्षभैः प्रायश्चित्तन्तु चलने दीक्षायां व्यउदाहृतः तञ्चकार यथा न्यायं ब्राह्मणैरनुमोदितः समाप्य यज्ञं विधिवत्तर्पयित्वार्थिनो द्विजान् ऋत्विग्भ्यः पूजयित्वान्यान् ऋषींश्च कुरु सत्तमा। श्रीशुक उवाच उद्वापनस्नानहेतोर्यमुनातीरमागतम् श्रुत्वा तूर्णं कलिङ्गेशो दन्तवक्रः सहानुजः महत्यासेनया युक्तो गजानीकसमन्वितः गच्छन्तं द्वारकां कृष्णं पथि रोद्धुं समाययौ सोऽभ्येत्य पथि गच्छन्तं वृतं यदुकुमारकैः कान्ताषोडशसाहस्रशिबिका परिवारितम् राजन्यसार्थानुगतं महर्षिगणसेवितम् ऋत्विक्पुरोहिताचार्यब्राह्मणैश्च समन्वितम् दन्तवक्रोरुणन्मूढो मृगेन्द्रं जम्बुको यथा रुग्मिणः शिशुपालस्य पौण्ड्रकस्य च दुर्मतेः परलोकगतानां च कुर्वन् पारोक्ष्यसौहृदम् पदातिः पथि संरोद्धुं गदापाणिः प्रकम्पयन् पद्भ्यां महीं महाराजमहासत्त्वो व्यदृश्यत तन्तथा यान्तमालोक्य गदामादाय सत्वरः अवप्लुत्य रथात् कृष्णः सिन्धुं वेलेव प्रत्यगात् गदामुद्यम्य कालिङ्गो मुकुन्दं प्राह दुर्मदः दिष्ट्या कृष्णभवानद्य मम दृष्टिपथं गतः त्वामद्य द्वन्द्वयुद्धेन हनिष्याम्यविलम्बितम् त्वं मातुलेयो नः कृष्णमित्रधृक्पारदारिकः विश्वासघाती बन्धुघ्नः सततं कलहप्रियः पौण्ड्रकं मातुलेयं मे सङ्ख्ये सूदितवानसि रुग्मी च शिशुपालश्च भ्रातरौ मे त्वया हतौ अतस्त्वान् गदया मन्दहनिष्ये वज्रकल्पया तेनानृण्यमुपैम्यज्ञमित्राणां मित्रवत्सलः
बन्धुरूपमरिं हन्याद्व्याधिन्देहचरं यथा इति लोकप्रवादोऽस्ति तेन दोषोऽपि नास्ति मे। एवं रूक्षैश्च वचनैः कृष्णं तोत्रैरिव द्विपम् गदया ताडयत्कृष्णं सिंहवद्व्यनदच्च सः। गदयाभिहतोऽप्याजौ न च चालयदूत्तमः गदया व्यहनद्गुर्व्या कौमोदक्यास्तनान्तरे। गाढनिर्भिन्नहृदय उद्वमन् रुधिरं मुखात् प्रसार्य केशबाह्वङ्घ्रीन् गतासुर्व्यपतद्भुवि। ततः सूक्ष्मतरं ज्योतिः कृष्णमाविशदुद्धृतम् पश्यतां सर्वभूतानां यथा चैद्यस्य सङ्गरे। भ्रातरन्निहतं दृष्ट्वा दन्तवक्त्रं विडूरथः मूर्छितो भ्रातृशोकेनाप्यसि चर्म समाददे। सोऽवप्लुत्य रथात्तूर्णं विधुन्वन् खड्गमुत्तमम् अभिदुद्रावगोविन्दं पद्भ्यामुर्वीं प्रकम्पयन्। तस्य बाणेन चिच्छेदखड्गं यादवनन्दनः ततो जग्राहनिशितां शक्तिं घोरां विडूरथः। तया प्रहर्तुं गोविन्दमभिनिश्चित्य सङ्गरे क्षणेनाभिससाराज्ञश्चापमुक्तो यथा शरः। तस्य चापततः कृष्णश्चक्रेण क्षुरनेमिना शिरोजहारराजेन्द्रसकिरीटं सकुण्डलम्। एवं निहत्य समरे दन्तवक्त्रविडूरथौ कालयामास तत्सैन्यं जगृहे वारणादिकम्। भूयः पुष्परथं दिव्यमारुह्य समलङ्कृतम् सहितः सात्वतगणैरीडितः सुरमानुषैः मुनिभिः सिद्धगन्धर्वैर्विद्याधरमहोरगैः अप्सरोभिः पितृगणैर्यक्षकिन्नरचारणैः उपगीयमानविजयः कुसुमैरभिवर्षितः वृतश्च वृष्णिप्रवरैर्विवेशालङ्कृतं पुरम्। एवं योगेश्वरः कृष्णो भगवान् देवकीसुतः ईयते पशुदृष्टीनां जीयते जयतीति सः। तस्य कर्माण्युदाराणि पुण्यश्लोकस्य भारत शक्यन्ते कथितुं नैव वर्षाणामयुतैरपि। एवमारभ्य राक्षस्याः पूतनायाः परन्तप भूभारभूतानसुरान् जघान मधुसूदनः। श्रीशुक उवाच सुखं स्वपुर्यान्यवसद्वारकायां श्रियः पतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्णिपुङ्गवैः स्त्रीभिश्चोत्तमवेषाभिर्नवयौवनकान्तिभिः कन्दुकैर्हर्म्यसौधेषु क्रीडन्तीभिस्तडिद्युभिः नित्यं सङ्कुलमार्गायां मदच्युद्भिर्मतङ्गजैः स्वलङ्कृतैर्भटैरश्वैरथैश्च कनकोज्ज्वलैः उद्यानोपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशद्भृङ्गविहगैर्नादितायां समन्ततः रेमे षोडशसाहस्रपत्नीनामेकवल्लभः तावन्ति बिभ्रद्रूपाणि तद्गेहेषु महर्धिषु प्रोत्फुल्लोत्पलकल्हारकुमुदां भोजरेणुभिः वासितामलतो येषु कूजद्विजकुलेषु च विजहारविगाह्याम्भोह्रदिनीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धः स्वयोषिताम् उपगीयमानो गन्धर्वैर्मृदङ्गपणवानकान् वादयद्भिर्मुदा वीणाः सूतमागधवन्दिभिः सेव्यमानोच्युतस्ताभिर्हसन्तीभिश्चरेचकैः प्रतिषिञ्चन् विचिक्रीडे मुखरः शक्तिभिः स्वयम् ताः क्लिन्नवस्त्रविवृतोरुकुचप्रदेशाः सिञ्चन्त्य उद्धृतबृहत्कबरप्रसूनाः कान्तस्य रेचकजिहीर्षतयोपगुह्य जातस्मरोत्स्मयलसद्वदना विरेजुः कृष्णस्तु तत्स्तनविषज्जितकुङ्कुमस्रक्रीडाभिसङ्गतसकुन्तलकुन्दगन्धः
सिञ्चन्मुहुर्युवतिभिः परिषिच्यमानो रेमे करेणुभिरिवे भपतिः परीतः गृहेषु तासामनिवार्य ईश्वरो निरस्तसां व्यातिशयो व्यवस्थितः रेमे रमाभिर्निजसौख्यसम्प्लुतो यथेतरो गार्हकमेधिकांश्चरन् इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि पदवीन्न विदुर्यदीयाम् भेजुर्मुदा विरतमेधितयानुरागः सावलोकनवसङ्गमलज्जयैव श्रीशुक उवाच एवं वेदोदितं धर्ममनुतिष्ठन् सतां गतिः गृहन् धर्मार्थकामानां मुहुः सन्दर्शयन् पदम् एवं शासति भूचक्रं चक्रपाणौ जनार्दने द्वारका वृष्णिनिलया योजनद्वादशायुता मुनिभिर्ब्राह्मणैश्चैव क्षत्रियैश्चापि वन्दिभिः आसीत् पूर्णा कुरुश्रेष्ठ सततं समलङ्कृता पिण्डारकात् कुरुक्षेत्रात् सालग्रामाच्च पुष्करात् वाराणस्याः प्रयागाच्च वेङ्कटाच्च श्रीगिरेरपि स्यानन्दूराच्च गोकर्णाच्चन्द्रतीर्थाच्च शोभनात् सह्याद्रेश्च भृगुक्षेत्रात् कुमारनिलयादपि गोदावरीतटात् पुण्यान्नर्मदानिकटादपि शूर्पाकारात् प्रभासाच्च पुण्यात् बदरिकाश्रमात् पावनान्नैमिषारण्यात् ब्रह्मदुर्गाच्च दुर्गमात् आययुर्मुनयः शान्ता नित्यव्रतपरायणाः अभक्षा वायुभक्षाश्च निराहारा दृढव्रताः वल्कलाजिनसंवीता जटिनश्चापि मुण्डिनः त्रिकालस्नायिनश्चैव मौनव्रतपरायणाः वेदस्वाध्यायनिरतास्तुतिस्तोत्रपरायणाः ध्यानैकतानमनसः समाधौ कृतनिश्चयाः त्वगस्थिमात्रावयवाः शिराधमनिसन्तताः आगत्य मुनयो राजन् सर्वतः शान्तचेतसः उपासत महाराजनित्यं तत्त्वैकचिन्तकाः क्षत्रियैश्च महावीर्यैर्ब्राह्मणैश्च तपोधनैः सूतैश्च मागधैश्चैव श्लोकस्तुतिपरायणैः पूर्णमङ्गलघोषैश्च वादित्राणाञ्च निस्वनैः निर्घुष्टा ब्रह्मघोषैश्च द्वारका कुरुनन्दन क्षेत्राणामपि सर्वेषां तीर्थानां चाघहारिणां देवदेवस्य सान्निध्यादग्रण्या च बभूव सा आस्थितस्य परं धर्मं कृष्णस्य गृहमेधिनः आसन् 16,000 शताधिकाः तासां स्त्रीरत्नभूतानामष्टौ याः प्रागुदाहृताः रुक्मिणीप्रमुखा राजन् तत्पुत्राश्चानुपूर्वशः एकैकस्यान् 10 कृष्णो जीजनदात्मजान् यावत्य आत्मनो भार्यास्त्वमोघगतिरीश्वरः तेषामुद्दामवीर्याणामष्टादश महारथाः आसन्नुदारयशसस्तेषान्नामानि मे शृणु प्रद्युम्नश्चारुदेष्णश्च दीप्तिमान् भानुरेव च साम्बो मित्रबृहद्भानु भानुविन्दो वृकोरुणः पुष्करो देवभानुश्च श्रुतदेवः सुनन्दनः चित्रभानुर्वरूथश्च कविर्न्यग्रोध एव च त्रिवक्रायाविशोकश्च पुत्रः कृष्णमनुव्रतः आसीच्छिष्यो नारदस्य ददौ चित्तमखण्डितम् येनोक्तं सात्वतं तन्त्रं यज्ञात्वा मूर्तिमान् भवेत् यत्र स्त्रीशूद्रदाशानां संस्कारो वैष्णवः स्मृतः एतेषामपि राजेन्द्रतनुजानां मधुद्विषः प्रद्युम्न आसीत् प्रथमः पितृवद्रुग्मिणीसुतः स रुग्मिणो दुहितरमुपयेमे महारथः तस्यान्ततो निरुद्धो भून्नागायुतबलान्वितः स चापि रुग्मिणः पौत्रीन् दौहित्रो जगृहे ततः
वज्रस्तस्यामभूद्यस्तु मौसलादवशेषितः प्रतिबाहुरभूत्तस्मात् सुबाहुस्तस्य चात्मजः सुबाहोरुग्रसेनो भूच्छतसेनस्तु तत्सुतः न ह्येतस्मिन् कुले जाता अधना अबहुप्रजाः अल्पायुषोऽल्पवीर्या वा अब्रह्मण्याश्च जज्ञिरे यदुवंशे प्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुमपि वर्षायुतैर्नृप 3 कोट्यः सहस्राणामष्टाशीतिशतानि च आसन् यदुकुमाराणामाचार्या इति न श्रुतम् संख्यानं यादवानां कः करिष्यति महात्मनां यत्रायुतानामयुतं रक्षन्नास्ते स आहुकः देवासुराः वहता ये दैतेयाः सुदारुणाः ते चोत्पन्ना मनुष्येषु प्रजा दृप्ता बबाधिरे तन्निग्रहाय हरिणा प्रोक्ता देवा यदोः कुले अवतीर्णाः कुलशतं येषामेकाधिकं नृप तेषां प्रमाणं भगवान् प्रभुत्वे चाभवद्हरिः ये चानुवर्तिनस्तस्य ववृधुः सर्वयादवाः शय्यासनाटनालापक्रीडास्नानाशनादिषु न विदुः सन्तमात्मानं वृष्णयः कृष्णचेतसः ईजे क्रतुभिरात्मानं सर्ववेदार्थसङ्ग्रहम् स्वयोगमायारचितैः कुरुक्षेत्रे द्विषट्समाः कृष्णगाध्यसितावन्ति रामाचार्योद्धवेश्वरः दीक्षितो ग्रण्यपत्नीभिः पुण्यश्लोकः सहाग्रणीः तीर्थं चक्रे नृणां यो यदजनियदुषु स्वस्सरित्पादशौचं षड्भिश्चाप्तं स्वरूपं पर उरसि रमा सर्वदा यस्य चास्ते यच्छास्त्रं तत्प्रमाणं यदनु च सदसौद्यक्तयो यत्र धर्माः कृष्णस्यैतन्न चित्रं क्षितिभरहरणं कालचक्रायुधस्य जयति जननिवासो देवकी जन्मवादो नियमकृतपदाब्जैर्दस्युपीडां स्वदोर्भिः मुदमुभयदृशीनां श्रीनिकेतात्ममूर्त्या स्मरवपुरबलानां स्निग्धहासेक्षया च यो ह्यात्मा जगदादिमध्यनिधनो यो व्यक्तजीवेश्वरो यः सृष्ट्वेदमनुप्रविष्टऋषिणा चक्रे पुनः संहिताम् यं सम्पद्य जहात्यजामनुषयी सुप्तः कुलायं यथा तं कैवल्यनिरस्तयोनिमभयं ध्यायेदजस्रं हरिम् इत्थं परस्य निजधर्मरिरक्षयात्तलीलातनोस्तदनुरूपविडम्बनानि कर्माणि कर्मकषणानि यदुत्तमस्य गायेदमुष्यपदयोरनुवृत्तिमिच्छन् मर्त्यस्तयानुसवमेधितयानुवृत्त्या श्रीमत्कथाश्रवणकीर्तनचिन्तयैति तद्धामदुष्करकृतं जनतापवर्गं ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यदर्थे सूत उवाच य इदमनुशृणोति श्रावयेद्वा मुरारेश्चरितममृतकीर्तेर्वर्णितं व्यासपुत्रैः जगदघभिदलं तद्भक्तकर्णावतंसं भगवति कृतचित्तो याति तत्क्षेमधाम।